इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानन्द झाः। प्रथमं मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे गौतम बुद्ध नगरस्य जेवरस्थले नोएडान्तराष्ट्रिय विमानपत्तनस्य आधारशिलां स्थापितवान्। अत्र अवसरे सः उक्तवान् यत् एतत् विमानपत्तनम् आधुनिक्याः आधारभूत संरचनायाः मार्गं प्रशस्तं कृत्वा विकासे महत्वपूर्णं योगदानं करिष्यति। प्रधानमन्त्री अस्य मासस्य अष्टाविंशति दिनांके रविवासरे आकाशवाणीतः मन की बात इत्यस्मिन् कार्यक्रमे देश विदेशस्थैः जनैः साकं स्वविचारान् संविभाजयिष्यति। राष्ट्रव्यापिनः कोविड रोधी सूच्यौषध प्रदानाभियानस्य अन्तर्गतं साम्प्रतं यावत् प्रायः एकं अर्बुदं 20 कोटिः 17 लक्षं च सूच्यौषध मात्राः जनेभ्यः प्रदत्ताः। अपि च इण्डोनेशिया ओपन बैडमिण्टन स्पर्धा श्रृंखलायां महिलैकल वर्गे भारतस्य पीवी सिन्धुः जर्मनी देशीयां यवोन लीम पराजित्य प्रागुपान्ति चक्रं प्रविष्टा। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः एकता भावनया युध्यते। संकटमिदं इदानीम् अपि पूर्णतः न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां च नैव आचरन्तु। अपि च अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्रमोदी उत्तरप्रदेशे गौतम बुद्ध नगरस्य जेवरस्थले नोएडान्तराष्ट्रिय विमानपत्तनस्य आधारशिलां स्थापितवान्। अत्र अवसरे श्रीमोदी उक्तवान् यत् एतत् विमानपत्तनम् आधुनिक्याः आधारभूत संरचनायाः मार्गं प्रशस्तं कृत्वा विकासे महत्वपूर्णं योगदानं करिष्यति। श्रीमोदी उक्तवान् यत् जेवरे नवीनाकर्षणाय औद्योगिक वृद्धेः गतिं तीव्रां कर्तुं स्थानीयोत्पादान् च राष्ट्रियापणं यावत् प्रापयितुं विमानस्थानकमिदं महत्वपूर्णां भूमिकां निर्वक्ष्यति। अनेन व्यवसायैः सह वृत्तीनाम् अपि अवसराः उपलब्धाः भविष्यन्ति। वायुस्थानकस्य प्रथमचरणस्य विकासः 10,000 कोटिरूप्यकैः क्रियते। एतत् वायुस्थानकम् उत्तरभारताय प्रमुखं प्रवेशद्वारं भविष्यति। दिल्ली, नोएडा, गाजियाबाद, अलीगढ़, आगरा, फरीदाबादादीनां यात्रिणः अनेन लाभान्विताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी अस्य मासस्य 28 दिनांके रविवासरे आकाशवाणीतः मन की बात इत्यस्मिन् कार्यक्रमे देश विदेशस्थैः जनैः साकं स्वविचारान् संविभाजयिष्यति। मासिकस्य आकाशवाणी कार्यक्रमस्य एतत् 83तमं संस्करणं भविष्यति। अस्य संस्करणस्य कृते प्रधानमन्त्रिणा जनानां सम्मर्शाः आमन्त्रिताः। जनाः निज विचारान् नमो एप माई जीओवी पटलयोः स्थापयितुम् अर्हन्ति। एतदतिरिच्य जनाः दूरभाषेण अपि हिन्दी भाषया, आंग्लभाषया वा ध्वन्यांकन पूर्वकं निज सन्देशान् प्रकाशयितुम् अर्हन्ति। एतदर्थं निःशुल्क दूरभाष संख्या एवम् अस्ति 1800117800। दूरभाषीया व्यवस्था अद्य यावत् सर्वेभ्यः उद्घाटिता भविष्यति। अद्य संविधान दिवसः अस्ति। संसदः केन्द्रीय कक्षे एतद् अभिलक्ष्य समारोहः आयोजयिष्यते। राष्ट्रपतिः रामनाथ कोविन्दः अत्र प्रामुख्येन उपस्थितः भविष्यति। राष्ट्रव्यापिनः कोविड रोधी सूच्यौषध प्रदानाभियानस्य अन्तर्गतं साम्प्रतं यावत् प्रायः 1 अर्बुदं 20 कोटिः 17 लक्षं च सूच्यौषध मात्राः जनेभ्यः प्रदत्ताः। साम्प्रतं राष्ट्रिय स्तरे स्वस्थतामितिः 98.33% अस्ति। अन्ते क्रीडावार्तासु, इण्डोनेशिया ओपन बैडमिण्टन स्पर्धा श्रृंखलायां महिलैकल वर्गे भारतस्य पीवी सिन्धुः जर्मनी देशीयां यवोन लीम पराजित्य प्रागुपान्त्य चक्रं प्रविष्टा।